ॐ श्री गणेशाय नमः। अथ श्री नारायण हृदय स्तोत्रम् विनियोगः। ॐ अस्य श्री नारायण हृदय स्तोत्र महामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः नारायणो देवता नारायण पीत्यर्थे जपे विनियोगः। ध्यानम् उद्यदादित शङ्कासं पीतवासं चतुर्भुजं शङ्खचक्रगदापाणिं ध्याये लक्ष्मीपतिं हरिम्। ॐ नारायणः परं ज्योतिर् आत्मा नारायणः परः नारायणः परं ब्रह्मा नारायण नमोऽस्तुते। नारायणः परो देवो धाता नारायणः परः नारायणः परो धाता नारायण नमोऽस्तुते। नारायणः परं धाम ध्यानं नारायणः परः नारायणो परो धर्मो नारायण नमोऽस्तुते। नारायणः परो देवो विद्या नारायणः परः विश्वं नारायणः साक्षात् नारायण नमोऽस्तुते। नारायणाद् विधिर्जातो जातो नारायणाद् भवः जातो नारायणादिन्द्रो नारायण नमोऽस्तुते। रविर्नारायणस्तेजः चन्द्रो नारायणो महा वह्नि नारायणः साक्षात् नारायण नमोऽस्तुते। नारायण उपास्यः स्यात् गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तुते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं हरिर्नारायणः शुद्धिर्नारायण नमोऽस्तुते। निगमा वेदितानन्ता कल्याणगुणवारिधि नारायण नमस्तेस्तु नरकारणवतारका जन्ममृत्युजरा व्याधि पारतन्त्रादिभिः सदा दोषैर्स्पृष्टरूपाय नारायण नमोऽस्तुते। वेदशास्त्रार्थविज्ञान साध्यभक्तेकगोचरा नारायण नमोऽस्तेस्तु मामुद्धर भवार्णवात् नित्यानन्दमहोदारा परात्पर जगत्पते। नारायण नमस्तेस्तु मोक्षसाम्राज्यदायिने आब्रह्मस्तम्भपर्यन्ता मखिलात्ममहाश्रया सर्वभूतात्मभूतात्मन् नारायण नमोऽस्तुते। पालिता शेषलोकाय पुण्यश्रवणकीर्तना नारायण नमस्तेस्तु प्रलयोदकशायिने निरस्त सर्वदोषाय भक्त्यादिगुणदायिने नारायण नमस्तेस्तु त्वां विना नहि मे गतिः धर्मार्थकाममोक्षाख्य पुरुषार्थप्रदायिने नारायण नमस्तेस्तु पुनस्तेस्तु नमो नमः। नारायण त्वमेवासि दह्यराखे हृदि स्थितः प्रेरिता प्रेयमाणानां त्वया प्रेरितमानसः त्वदाज्ञां शिरसा कृत्वा भजामि जनपावनं नानोपासनमार्गाणां भवत्कृद्भावबोधकः भावार्थकृद् भवातीतो भवसौख्यप्रदो मम त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं त्वदधिष्ठानमात्रेण सवै सर्वार्थकारिणी त्वमेव तां पुरस्कृत्य मम कामान् समर्थय न मे त्वदन्यस्त्रातास्ति
त्वदन्यं न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यवर्धनम् यावत् संसारिको भावो मनस्तु भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वदा सर्वदा विभो पापीनामहमेकाग्रो दयालूनां त्वमग्रणीः दयानियो मदन्योऽस्ति तव कोऽत्र जगत्त्रये त्वयाहं नैव सृष्टे चेत् न स्यात् तव दयालुता आमयो वा नमसृष्टेत् दोषधस्य वृथोदयः पापसङ्गपरिश्रान्तः पापात्मा पापरूपधृक् त्वदन्यः कोऽत्र पापेभ्यः त्रातास्ति जगति तले त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देवदेव प्रार्थनादशकं चैव मूलाष्टकमतः परं यः पठे शृणुयान्नित्यं तस्य लक्ष्मीः स्थिरा भवेत् नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चैतद्विना कृतं तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः क्रुध्यति सर्वदा एतत् संकलितं स्तोत्रं सर्वाभीष्टफलप्रदं जपेत संकलितं कृत्वा सर्वाभीष्टमवाप्नुयात् नारायणस्य हृदयम् आदौ जपत्वा ततः परं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः पुनर्नारायणं जपत्वा पुनर्लक्ष्मीनुतिं जपेत् तद्वद्धूमादिकं कुर्यात् एतत् संकलितं शुभम् एवं मध्ये द्विवारेण जपेत् संकलितं शुभम् लक्ष्मीहृदयके स्तोत्रे सर्वमन्यत् प्रकाशितं सर्वान् कामानमवाप्नोति आदिव्याधिभयं हरेत् गोप्यमेतत् सदा कुर्यात् न सर्वत् प्रकाशयेत् इति गुह्यतमं शास्त्रं प्रोक्तं ब्रह्मादिभिः पुरा लक्ष्मीहृदय प्रोक्तेन विधिना साधयेत् सुधिः तस्मात् सर्वप्रयत्नेन साधयेत् गोपयेत् सुधिः यत्रैतत्पुस्तकं तिष्ठेत् लक्ष्मीनारायणात्मकम् भूतपैशाच वेताल भयं नैव तु सर्वदा भृगुवारे तथा रात्रौ पूजयेत् पुस्तकद्वयं सर्वदा सर्वदा स्तुत्यं गोपयेत् साधयेत् सुधिः गोपनात् साधना लोके धन्यो भवति तत्त्वतः ॐ नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तुते नारायणः परो देवो दाता नारायणः परः नारायणः परो दाता नारायण नमोऽस्तुते नारायणः परं धाम ध्यानं नारायणः परः नारायणो परो धर्मो नारायण नमोऽस्तुते नारायणः परो देवो विद्या नारायणः परः विश्वं नारायणः साक्षात् नारायण नमोऽस्तुते नारायणाद्विधिर्जातो जातो नारायणाद्भवः जातो नारायणादिन्द्रो नारायण नमोऽस्तुते रविर्नारायणस्तेजः चन्द्रो नारायणो महा वह्नि नारायणः साक्षात् नारायण नमोऽस्तुते नारायण उपास्यः स्यात् गुरुर्नारायणः परः नारायणः परो बोधो
नारायण नमोऽस्तुते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं हरिर्नारायणः शुद्धिर्नारायण नमोऽस्तुते। निगमा वेदितानन्ता कल्याणगुणवारिधे नारायण नमस्तेस्तु नरकारणवतारका। जन्ममृत्युजराव्याधि पारतन्त्रादिभिः सदा दोषैर्स्पृष्टरूपाय नारायण नमोऽस्तुते। वेदशास्त्रार्थविज्ञान साध्यभक्तेकगोचरा नारायण नमोऽस्तेस्तु मामुद्धर भवार्णवात्। नित्यानन्दमहोदारा परात्पर जगत्पते नारायण नमस्तेस्तु मोक्षसाम्राज्यदायिने। आब्रह्मस्तम्भपर्यन्ता मखिलात्ममहाश्रया सर्वभूतात्मभूतात्मन् नारायण नमोऽस्तुते। पालिता शेषलोकाय पुण्यश्रवणकीर्तना नारायण नमस्तेस्तु प्रलयोदकशायिने। निरस्तसर्वदोषाय भक्त्यादिगुणदायिने नारायण नमस्तेस्तु त्वां विना नहि मे गतिः। धर्मार्थकाममोक्षाख्य पुरुषार्थप्रदायिने नारायण नमस्तेस्तु पुनस्तेस्तु नमो नमः। नारायण त्वमेवासि दह्यराखे हृदि स्थितः प्रेरिता प्रेयमाणानां त्वया प्रेरितमानसः। त्वदाज्ञां शिरसा कृत्वा भजामि जनपावनं नानोपासनमार्गाणां भवत्कृद्भावबोधकः। भावार्थकृद् भवातीतो भवसौख्यप्रदो मम। त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं। त्वदधिष्ठानमात्रेण शवै सर्वार्थकारिणी। त्वमेव तां पुरस्कृत्य मम कामान् समर्थय। न मे त्वदन्यस्त्रातास्ति त्वदन्यं नहि दैवतं। त्वदन्यं नहि जानामि पालकं पुण्यवर्धनम्। यावत् संसारिको भावो मनस्तु भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वदा सर्वदा विभो। पापीनामहमेकाग्रो दयालूनां त्वमग्रणीः। दयानियो मदन्योऽस्ति तव कोऽत्र जगत्त्रये। त्वयाहं नैव सृष्टे चेत् न स्यात् तव दयालुता। आमयो वा नमसृष्टेत् दोषधस्य वृथोदयः। पापसङ्गपरिश्रान्तः पापात्मा पापरूपधृक्। त्वदन्यः कोऽत्र पापेभ्यः त्रातास्ति जगति तले। त्वमेव माता च पिता त्वमेव। त्वमेव बन्धुश्च सखा त्वमेव। त्वमेव विद्या द्रविणं त्वमेव। त्वमेव सर्वं मम देवदेव। प्रार्थनादशकं चैव मूलाष्टकमतः परं। यः पठे शृणुयान्नित्यं तस्य लक्ष्मीः स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं। लक्ष्मीहृदयकं स्तोत्रं यदि चैतद्विना कृतं तत्सर्वं निष्फलं प्रोक्तं। लक्ष्मीः क्रुध्यति सर्वदा। एतत् संकलितं स्तोत्रं सर्वाभीष्टफलप्रदं। जपेत संकलितं कृत्वा सर्वाभीष्टमवाप्नुयात्। नारायणस्य हृदयम् आदौ जपत्वा ततः परं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः। पुनर्नारायणं जपत्वा पुनर्लक्ष्मीनुतिं जपेत्। वद्धूमादिकं कुर्यात् एतत् संकलितं शुभम्।
एवं मध्ये द्विवारेण जपेत् संकलितं शुभं लक्ष्मी हृदयके स्तोत्रे सर्वमन्यत् प्रकाशितं सर्वान् कामानमवाप्नोति आदिव्याधिभयं हरेत् गोप्यमेतत् सदा कुर्यात् न सर्वत् प्रकाशयेत् इति गुह्यतमं शास्त्रं प्रोक्तं ब्रह्मादिभिः पुरा लक्ष्मी हृदय प्रोक्तेन विधिना साधयेत् सुधिः तस्मात् सर्वप्रयत्नेन साधयेत् गोपयेत् सुधिः यत्रैतत्पुस्तकं तिष्ठेत् लक्ष्मीनारायणात्मकं भूतपैशाच वेताल भयं नैव तु सर्वदा भृगुवारे तथा रात्रौ पूजयेत् पुस्तकद्वयं सर्वदा सर्वदा स्तुत्यं गोपयेत् साधयेत् सुधिः गोपनात् साधना लोके धन्यो भवति तत्त्वतः। ॐ नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तुते नारायणः परो देवो दाता नारायणः परः नारायणः परो दाता नारायण नमोऽस्तुते नारायणः परं धाम ध्यानं नारायणः परः नारायणो परो धर्मो नारायण नमोऽस्तुते नारायणः परो देवो विद्या नारायणः परः विश्वं नारायणः साक्षात् नारायण नमोऽस्तुते नारायणाद्विधिर्जातो जातो नारायणाद्भवः जातो नारायणादिन्द्रो नारायण नमोऽस्तुते रविर्नारायणस्तेजः चन्द्रो नारायणो महा वह्नि नारायणः साक्षात् नारायण नमोऽस्तुते नारायण उपास्यः स्यात् गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तुते नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं हरिर्नारायणः शुद्धिर्नारायण नमोऽस्तुते निगमावेदितानन्ता कल्याणगुणवारिधि नारायण नमस्तेस्तु नरकारणवतारका जन्ममृत्युजरा व्याधि पारतन्त्रादिभिः सदा दोषैर्स्पृष्टरूपाय नारायण नमोऽस्तुते वेदशास्त्रार्थविज्ञान साध्यभक्तेकगोचरा नारायण नमोऽस्तेस्तु मामुद्धर भवार्णवात् नित्यानन्दमहोदारा परात्पर जगत्पते नारायण नमस्तेस्तु मोक्षसाम्राज्यदायिने आब्रह्मस्तम्भपर्यन्ता मखिलात्ममहाश्रया सर्वभूतात्मभूतात्मन् नारायण नमोऽस्तुते पालिता शेषलोकाय पुण्यश्रवणकीर्तना नारायण नमस्तेस्तु प्रलयोदकशायिने निरस्त सर्वदोषाय भक्त्यादिगुणदायिने नारायण नमस्तेस्तु त्वां विना नहि मे गतिः धर्मार्थकाममोक्षाख्य पुरुषार्थप्रदायिने नारायण नमस्तेस्तु पुनस्तेस्तु नमो नमः नारायण त्वमेवासि दह्यराखे हृदि स्थितः प्रेरिता प्रेयमाणानां त्वया प्रेरितमानसः त्वदाज्ञां शिरसा कृत्वा भजामि जनपावनं नानोपासनमार्गाणां भवत्कृद्भावबोधकः भावार्थकृद् भवातीतो
भवसौख्यप्रदो मम त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं त्वदधिष्ठानमात्रेण शवै सर्वार्थकारिणी त्वमेव तां पुरस्कृत्य मम कामान् समर्थय न मे त्वदन्यस्त्रातास्ति त्वदन्यं न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यवर्धनम् यावत् संसारिको भावो मनस्तु भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वदा सर्वदा विभो पापीनामहमेकाग्रो दयालूनां त्वमग्रणीः दयानियो मदन्योऽस्ति तव कोऽत्र जगत्त्रये त्वयाहं नैव सृष्टे चेत् न स्यात् तव दयालुता आमयो वा नमसृष्टेत् दोषधस्य वृथोदयः पापसङ्गपरिश्रान्तः पापात्मा पापरूपधृक् त्वदन्यः कोऽत्र पापेभ्यः त्रातास्ति जगति तले त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देवदेव प्रार्थनादशकं चैव मूलाष्टकमतः परं यः पठे शृणुयान्नित्यं तस्य लक्ष्मीः स्थिरा भवेत् नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चैतद्विना कृतं तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः क्रुध्यति सर्वदा एतत् संकलितं स्तोत्रं सर्वाभीष्टफलप्रदं जपेत संकलितं कृत्वा सर्वाभीष्टमवाप्नुयात् नारायणस्य हृदयम् आदौ जपत्वा ततः परं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः पुनर्नारायणं जपत्वा पुनर्लक्ष्मीनुतिं जपेत् तद्वद्धूमादिकं कुर्यात् एतत् संकलितं शुभम् एवं मध्ये द्विवारेण जपेत् संकलितं शुभम् लक्ष्मीहृदयके स्तोत्रे सर्वमन्यत् प्रकाशितं सर्वान् कामानमवाप्नोति आदिव्याधिभयं हरेत् गोप्यमेतत् सदा कुर्यात् न सर्वत् प्रकाशयेत् इति गुह्यतमं शास्त्रं प्रोक्तं ब्रह्मादिभिः पुरा लक्ष्मीहृदय प्रोक्तेन विधिना साधयेत् सुधिः तस्मात् सर्वप्रयत्नेन साधयेत् गोपयेत् सुधिः यत्रैतत्पुस्तकं तिष्ठेत् लक्ष्मीनारायणात्मकं भूतपैशाच वेताल भयं नैव तु सर्वदा भृगुवारे तथा रात्रौ पूजयेत् पुस्तकद्वयं सर्वदा सर्वदा स्तुत्यं गोपयेत् साधयेत् सुधिः गोपनात् साधना लोके धन्यो भवति तत्त्वतः ॐ नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तुते नारायणः परो देवो दाता नारायणः परः नारायणः परो दाता नारायण नमोऽस्तुते नारायणः परं धाम ध्यानं नारायणः परः नारायणो परो धर्मो नारायण नमोऽस्तुते नारायणः परो देवो विद्या नारायणः परः विश्वं नारायणः साक्षात् नारायण नमोऽस्तुते नारायणाद्विधिर्जातो जातो नारायणाद्भवः जातो नारायणादिन्द्रो
नारायण नमोऽस्तुते। रविर्नारायणस्तेजः चन्द्रो नारायणो महा वह्नि नारायणः साक्षात् नारायण नमोऽस्तुते। नारायण उपास्यः स्यात् गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तुते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखम् हरिर्नारायणः शुद्धिर्नारायण नमोऽस्तुते। निगमा वेदितानन्ता कल्याणगुणवारिधि नारायण नमस्तेस्तु नरकारणवतारका जन्ममृत्युजराव्याधि पारतन्त्रादिभिः सदा दोषैर्स्पृष्टरूपाय नारायण नमोऽस्तुते। वेदशास्त्रार्थविज्ञान साध्यभक्तेकगोचरा नारायण नमोस्तेस्तु मामुद्धर भवार्णवात् नित्यानन्दमहोदारा परात्पर जगत्पते नारायण नमस्तेस्तु मोक्षसाम्राज्यदायिने आब्रह्मस्तम्भपर्यन्ता मखिलात्ममहाश्रया सर्वभूतात्मभूतात्मन् नारायण नमोऽस्तुते। पालिता शेषलोकाय पुण्यश्रवणकीर्तना नारायण नमस्तेस्तु प्रलयोदकशायिने निरस्त सर्वदोषाय भक्त्यादिगुणदायिने नारायण नमस्तेस्तु त्वां विना नहि मे गतिः धर्मार्थकाममोक्षाख्य पुरुषार्थप्रदायिने नारायण नमस्तेस्तु पुनस्तेस्तु नमो नमः। नारायण त्वमेवासि दह्यराखे हृदि स्थितः प्रेरिता प्रेयमाणानां त्वया प्रेरितमानसः त्वदाज्ञां शिरसा कृत्वा भजामि जनपावनं नानोपासनमार्गाणां भवत्कृद्भावबोधकः भावार्थकृद् भवातीतो भवसौख्यप्रदो मम त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं त्वदधिष्ठानमात्रेण शवै सर्वार्थकारिणी त्वमेव तां पुरस्कृत्य मम कामान् समर्थय न मे त्वदन्यस्त्रातास्ति त्वदन्यं नहि दैवतं त्वदन्यं नहि जानामि पालकं पुण्यवर्धनम् यावत् संसारिको भावो मनस्तु भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वदा सर्वदा विभो पापीनामहमेकाग्रो दयालूनां त्वमग्रणीः दयानियो मदन्योऽस्ति तव कोत्र जगत्त्रये त्वयाहं नैव सृष्टे चेत् न स्यात् तव दयालुता आमयो वा नमसृष्टेत् दोषधस्य वृथोदयः पापसङ्गपरिश्रान्तः पापात्मा पापरूपधृक् त्वदन्यः कोत्र पापेभ्यः त्रातास्ति जगति तले त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देवदेव प्रार्थनादशकं चैव मूलाष्टकमतः परं यः पठे शृणुयान्नित्यं तस्य लक्ष्मीः स्थिरा भवेत् नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चैतद्विना कृतं तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः क्रुध्यति सर्वदा एतत् संकलितं स्तोत्रं सर्वाभीष्टफलप्रदं जपेत संकलितं कृत्वा सर्वाभीष्टमवाप्नुयात्
नारायणस्य हृदयम् आदौ जपत्वा ततः परम् लक्ष्मी हृदयकं स्तोत्रम् जपेन्नारायणं पुनः पुनर्नारायणं जपत्वा पुनर्लक्ष्मीनुतिं जपेत् वद्धूमादिकं कुर्यात् एतत् संकलितं शुभम् एवं मध्ये द्विवारेण जपेत् संकलितं शुभम् लक्ष्मी हृदयके स्तोत्रे सर्वमन्यत् प्रकाशितं सर्वान् कामानमवाप्नोति आदिव्याधि भयं हरेत् गोप्यमेतत् सदा कुर्यात् न सर्वत् प्रकाशयेत् इति गुह्यतमं शास्त्रं प्रोक्तं ब्रह्मादिभिः पुरा लक्ष्मी हृदय प्रोक्तेन विधिना साधयेत् शुद्धिः तस्मात् सर्वप्रयत्नेन साधयेत् गोपयेत् शुद्धिः यत्र तत्पुस्तकं तिष्ठेत् लक्ष्मी नारायणात्मकम् भूतपैशाच वेताला भयं नैव तु सर्वदा भृगुवारे तथा रात्रौ पूजयेत् पुस्तकद्वयं सर्वदा सर्वदा स्तुत्यं गोपयेत् साधयेत् शुद्धिः गोपनात् साधना लोके धन्यो भवति तत्त्वतः। ॐ नारायणः परं ज्योतिर् आत्मा नारायणः परः नारायणः परं ब्रह्मा नारायण नमोऽस्तुते नारायणः परो देवो दाता नारायणः परः नारायणः परो दाता नारायण नमोऽस्तुते नारायणः परं धाम ध्यानं नारायणः परः नारायणो परो धर्मो नारायण नमोऽस्तुते नारायणः परो देवो विद्या नारायणः परः विश्वं नारायणः साक्षात् नारायण नमोऽस्तुते नारायणाद् विधिर्जातो जातो नारायणाद्भवः जातो नारायणादिन्द्रो नारायण नमोऽस्तुते रविर्नारायणस्तेजः चन्द्रो नारायणो महा वह्नि नारायणः साक्षात् नारायण नमोऽस्तुते नारायण उपास्यः स्यात् गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तुते नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं हरिर्नारायणः शुद्धिर्नारायण नमोऽस्तुते निगमा वेदितानन्ता कल्याणगुणवारिधि नारायण नमस्तेस्तु नरकारणवतारका जन्ममृत्युजरा व्याधि पारतन्त्रादिभिः सदा दोषैर्स्पृष्टरूपाय नारायण नमोऽस्तुते वेदशास्त्रार्थविज्ञान साध्यभक्तेकगोचरा नारायण नमोऽस्तेस्तु मामुद्धर भवार्णवात् नित्यानन्दमहोदारा परात्पर जगत्पते नारायण नमस्तेस्तु मोक्षसाम्राज्यदायिने आब्रह्मस्तम्भपर्यन्ता मखिलात्ममहाश्रया सर्वभूतात्मभूतात्मन् नारायण नमोऽस्तुते पालिता शेषलोकाय पुण्यश्रवणकीर्तना नारायण नमस्तेस्तु प्रलयोदकशायिने निरस्तसर्वदोषाय भक्त्यादिगुणदायिने नारायण नमस्तेस्तु त्वां विना नहि मे गतिः धर्मार्थकाममोक्षाख्य पुरुषार्थप्रदायिने नारायण नमस्तेस्तु पुनस्तेस्तु नमो नमः नारायण त्वमेवासि
दह्यराखे हृदि स्थितः प्रेरिता प्रेयमाणानां त्वया प्रेरितमानसः त्वदाज्ञां शिरसा कृत्वा भजामि जनपावनं नानोपासनमार्गाणां भवत्कृद्भावबोधकः भावार्थकृद् भवातीतो भवसौख्यप्रदो मम त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं त्वदधिष्ठानमात्रेण शवै सर्वार्थकारिणी त्वमेव तां पुरस्कृत्य मम कामान् समर्थय न मे त्वदन्यस्त्रातास्ति त्वदन्यं न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यवर्धनं यावत् संसारिको भावो मनस्तु भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वदा सर्वदा विभो पापीनामहमेकाग्रो दयालूनां त्वमग्रणीः दयानियो मदन्योऽस्ति तव कोऽत्र जगत्त्रये त्वयाहं नैव सृष्टे चेत् न स्यात् तव दयालुता आमयो वा नमसृष्टेत् दोषधस्य वृथोदयः पापसङ्गपरिश्रान्तः पापात्मा पापरूपधृक् त्वदन्यः कोऽत्र पापेभ्यः त्रातास्ति जगति तले त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देवदेव प्रार्थनादशकं चैव मूलाष्टकमतः परं यः पठे शृणुयान्नित्यं तस्य लक्ष्मीः स्थिरा भवेत् नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चैतद्विना कृतं तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः क्रुध्यति सर्वदा एतत् संकलितं स्तोत्रं सर्वाभीष्टफलप्रदं जपेत संकलितं कृत्वा सर्वाभीष्टमवाप्नुयात् नारायणस्य हृदयम् आदौ जपत्वा ततः परं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः पुनर्नारायणं जपत्वा पुनर्लक्ष्मीनुतिं जपेत् तद्वद्धूमादिकं कुर्यात् एतत् संकलितं शुभम् एवं मध्ये द्विवारेण जपेत् संकलितं शुभम् लक्ष्मीहृदयके स्तोत्रे सर्वमन्यत् प्रकाशितं सर्वान् कामानमवाप्नोति आदिव्याधिभयं हरेत् गोप्यमेतत् सदा कुर्यात् न सर्वत् प्रकाशयेत् इति गुह्यतमं शास्त्रं प्रोक्तं ब्रह्मादिभिः पुरा लक्ष्मीहृदय प्रोक्तेन विधिना साधयेत् सुधिः तस्मात् सर्वप्रयत्नेन साधयेत् गोपयेत् सुधिः यत्रैतत्पुस्तकं तिष्ठेत् लक्ष्मीनारायणात्मकं भूतपैशाच वेताल भयं नैव तु सर्वदा भृगुवारे तथा रात्रौ पूजयेत् पुस्तकद्वयं सर्वदा सर्वदा स्तुत्यं गोपयेत् साधयेत् सुधिः गोपनात् साधना लोके धन्यो भवति तत्त्वतः ॐ नारायणः परं ज्योतिर् आत्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तुते नारायणः परो देवो दाता नारायणः परः नारायणः परो दाता नारायण नमोऽस्तुते नारायणः परं धाम ध्यानं नारायणः परः नारायणो परो धर्मो नारायण नमोऽस्तुते
नारायणः परो देवो विद्यानारायणः परः विश्वं नारायणः साक्षात् नारायण नमोऽस्तुते नारायणाद्विधिर्जातो जातो नारायणाद्भवः जातो नारायणादिन्द्रो नारायण नमोऽस्तुते रविर्नारायणस्तेजः चन्द्रो नारायणो महा वह्नि नारायणः साक्षात् नारायण नमोऽस्तुते नारायण उपास्यः स्यात् गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तुते नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं हरिर्नारायणः शुद्धिर्नारायण नमोऽस्तुते निगमा वेदितानन्ता कल्याणगुणवारिधि नारायण नमस्तेस्तु नरकारणवतारका जन्ममृत्युजराव्याधि पारतन्त्रादिभिः सदा दोषैर्स्पृष्टरूपाय नारायण नमोऽस्तुते वेदशास्त्रार्थविज्ञान साध्यभक्तेकगोचरा नारायण नमोस्तेस्तु मामुद्धर भवार्णवात् नित्यानन्दमहोदारा परात्पर जगत्पते नारायण नमस्तेस्तु मोक्षसाम्राज्यदायिने आब्रह्मस्तम्भपर्यन्ता मखिलात्ममहाश्रया सर्वभूतात्मभूतात्मन् नारायण नमोऽस्तुते पालिता शेषलोकाय पुण्यश्रवणकीर्तना नारायण नमस्तेस्तु प्रलयोदकशायिने निरस्त सर्वदोषाय भक्त्यादिगुणदायिने नारायण नमस्तेस्तु त्वां विना नहि मे गतिः धर्मार्थकाममोक्षाख्य पुरुषार्थप्रदायिने नारायण नमस्तेस्तु पुनस्तेस्तु नमो नमः नारायण त्वमेवासि दह्यराखे हृदि स्थितः प्रेरिता प्रेयमाणानां त्वया प्रेरितमानसः त्वदाज्ञां शिरसा कृत्वा भजामि जनपावनं नानोपासनमार्गाणां भवत्कृद्भावबोधकः भावार्थकृद् भवातीतो भवसौख्यप्रदो मम त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं त्वदधिष्ठानमात्रेण शवै सर्वार्थकारिणी त्वमेव तां पुरस्कृत्य मम कामान् समर्थय न मे त्वदन्यस्त्रातास्ति त्वदन्यं नहि दैवतं त्वदन्यं नहि जानामि पालकं पुण्यवर्धनं यावत् संसारिको भावो मनस्तु भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वदा सर्वदा विभो पापीनामहमेकाग्रो दयालूनां त्वमग्रणीः दयानियो मदन्योऽस्ति तव कोऽत्र जगत्त्रये त्वयाहं नैव सृष्टे चेत् न स्यात् तव दयालुता आमयो वा नमसृष्टेत् दोषधस्य वृथोदयः पापसङ्गपरिश्रान्तः पापात्मा पापरूपधृक् त्वदन्यः कोऽत्र पापेभ्यः त्रातास्ति जगति तले त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देवदेव प्रार्थनादशकं चैव मूलाष्टकमतः परं यः पठे शृणुयान्नित्यं तस्य लक्ष्मीः स्थिरा भवेत् नारायणस्य हृदयं सर्वाभीष्टफलप्रदं
लक्ष्मीहृदयकं स्तोत्रं यदि चेतद्विना कृतं तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः क्रुध्यति सर्वदा। एतत् संकलितं स्तोत्रं सर्वाभीष्टफलप्रदं जपेत संकलितं कृत्वा सर्वाभीष्टमवाप्नुयात्। नारायणस्य हृदयम् आदौ जपत्वा ततः परं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः पुनर्नारायणं जपत्वा पुनर्लक्ष्मीनुतिं जपेत्। वद्धूमादिकं कुर्यात् एतत् संकलितं शुभम् एवं मध्ये द्विवारेण जपेत् संकलितं शुभम्। लक्ष्मीहृदयके स्तोत्रे सर्वमन्यत् प्रकाशितम् सर्वान् कामानमवाप्नोति आदिव्याधिभयं हरेत्। गोप्यमेतत् सदा कुर्यात् न सर्वत् प्रकाशयेत् इति गुह्यतमं शास्त्रं प्रोक्तं ब्रह्मादिभिः पुरा। लक्ष्मीहृदय प्रोक्तेन विधिना साधयेत् सुधिः तस्मात् सर्वप्रयत्नेन साधयेत् गोपयेत् सुधिः। यत्रैतत्पुस्तकं तिष्ठेत् लक्ष्मीनारायणात्मकं भूतपैशाच वेताल भयं नैव तु सर्वदा। भृगुवारे तथा रात्रौ पूजयेत् पुस्तकद्वयं सर्वदा सर्वदा स्तुत्यं गोपयेत् साधयेत् सुधिः। गोपनात् साधना लोके धन्यो भवति तत्त्वतः।